अथ शनिस्तोत्रम्। अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुपछन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषा गणेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टत् स्वदीयवारे सरनरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिसंहरते पिनाकी एकस्त्रिधारुग्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परसः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रोऽन्तको यमः सौरी शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय पठेत शनैश्चरकृतां पीडा न कदाचित् भविष्यति इति श्रीदशरथप्रोक्तं श्रीशनैश्चरस्तोत्रं सम्पूर्णम्।